अस्मिन् क्रमे अहं संस्थानगीतिकां प्रस्तोतुं लावण्या भगिनीम् आह्वयामि। कृपया आगत्य संस्थानगीतिकां प्रस्तौतु। लावण्या भगिनी। सर्वेभ्यो नमो नमः। श्रुतिसारभारविचारहारं ग्राहयत् प्रतिफलमलं निजसंस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम् ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत् श्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादि कविकमनीय रचना सारकं गुणिमन्दिरम् भवभूति पञ्चमवेद भारत भावभावन चिन्दिरम् कवि कालिदास कला कलापं दर्शयत् कवि संश्रितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् प्राकृतकवित्वविकासकं मृदुपालिकाव्यविभावकम् पुरुषार्थ पथ संसर्जकं प्रादेशिकं गुरुदर्शकम् भाषा प्रसारण धर्मलीनमलौकिकं बुधभावितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् योग प्रयोग पुराहितादि सुराश्च वैभवरक्षकम् निद्रानिमीलितचक्षुषां धृतमेव नेत्रविमोचकम् साहित्यदर्शनमूलभित्तिनवीनकविगुणशोधकम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम्। जयतु भारतं, जयतु संस्कृतं, जयतु भारतम्। धन्यवादः महोदय।